नमस्काराः श्रोतृवृन्देभ्यः। साम्प्रतं भवन्तः शृण्वन्ति संस्कृत साप्ताहिकीति कार्यक्रमम्, यत्र वयं संस्कृतजगतः नानाविधान् ज्ञान सम्पृक्तान् हर्षाभिवर्धकान् घटनाक्रमान् सूचनाश्च श्रावयामः। अहमस्मि कार्यक्रमस्य समुद्घोषकः कृष्णप्रसादोपाध्यायः। मान्याः, नीतिशास्त्राणां विशालः भण्डारः अस्ति अस्मत्संस्कृतभाषायाम्। अत्र शास्त्रेषु नीतिपरकाणाम् उपदेशानां महत्तमः सङ्ग्रहः। का तावत् नीतिः इत्युक्ते किं कर्तव्यं, कथं कर्तव्यं, कः कर्ता, कस्मै कर्तव्यं चेति विवेकपूर्णनिर्णयस्य संविधानप्रस्तुतिर्नाम नीतिः। नीतयः सुवचान् सत्त्वेन उच्यन्ते चेत् सूक्तयः सुभाषिताः वा कथ्यन्ते। शृणुमस्तावत् अद्यतनं सुभाषितं। मधुरस्वरेण च प्रस्तौति श्री रूपलाल शर्मा। दाक्षिण्यं स्वजने दया परजने, शाठ्यं सदा दुर्जने, प्रीतिः साधुजने नयो नृपजने, विद्वज्जने चार्जवम्, शौर्यं शत्रुजने क्षमा गुरुजने, कान्ताजने धृष्टता, ये चैवं पुरुषाः कलासु कुशलास्तेष्वेव लोकः स्थितिः, तेष्वेव लोकः स्थितिः। अर्थात जिन पुरुषों में अपने लोगों के प्रति विनम्रता, दीनों के प्रति दया, दुष्टों के प्रति दुष्टता, सज्जनों में प्रीति, राजा से नीति युक्त बर्ताव, विद्वानों के प्रति सरलता, शत्रु के प्रति शौर्य, गुरुजनों के प्रति क्षमाशीलता तथा स्त्रियों से उनकी प्रकृति के अनुकूल व्यवहार रहता है, ऐसे पुरुष की ही संसार में प्रतिष्ठा एवं सम्मान होता है। रूपलाल शर्मणे साधुवादाः। मित्राणि, मन्येऽहं स्मरन्ति भवन्तः प्रसङ्गः इति अस्ति अग्रिमा प्रस्तुतिः। चलामस्तावत् नरेन्द्र दत्त सेमवालं प्रति, यः इदानीं शिवपञ्चाक्षरस्तोत्रतः सुमधुरध्वनिना प्रस्तौति प्रसङ्गमेकम्। शृणुमश्च अद्य सः पञ्चाक्षरेषु कमक्षरं गायनाय चिनोति। नागेन्द्रहाराय त्रिलोचनाय अस्माङ्गरागाय महेश्वराय, नागेन्द्रहाराय त्रिलोचनाय अस्माङ्गरागाय महेश्वराय, नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय, नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ॐ नमः शिवाय, नमः शिवाय, ॐ नमः शिवाय। मन्दाकिनी सलिलचन्दन चर्चिताय, नन्दीश्वर प्रमथनाथ महेश्वराय, मन्दार पुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ॐ नमः शिवाय। साधु साधु, सुमधुरं श्रावितं सेमवालेन। सम्मान्याः श्रोतारः, अस्मात् शिवपञ्चाक्षरस्तोत्रप्रसङ्गानन्तरम् अधुना अग्रे सरामः, यत्र आसप्ताहं प्रसार्यमाणाः वार्ताः प्रस्तूयन्ते।
वस्तुतः आकाशवाण्याः पप्राथमिकं दायित्वमपि अस्ति वार्ताप्रसारणमेव। कार्यक्रमस्यास्य अंगेऽस्मिन् साप्ताहिक्यः वार्ताश्च प्रस्तौति डॉक्टर सुषमा। प्रधानमन्त्रिणा नरेन्द्र मोदिना नेपाल प्रधानमन्त्रिणा पुष्प कमल दहल प्रचण्ड वर्येण समं नवदिल्ल्यां द्विपक्षीय वार्ता विहिता। देशयोर्मध्ये विभिन्न क्षेत्रेषु 7 सन्धिपत्राणि हस्ताक्षरितानि। गृहमन्त्रिणा अमितशाहेन मणिपुरे हिंस्रघटनान् अन्वीक्षितुम् उच्चन्यायालयस्य सेवानिवृत्तन्यायाधीशस्य अध्यक्षताम् अन्वीक्षणस्य घोषणा विहितास्ति। केन्द्रशासित प्रदेशे जम्मूकश्मीरे विश्व दुग्ध दिवसः आमानितः। केन्द्रीय मन्त्रिणा अनुराग सिंह ठाकुरेणोक्तं यत् गत 9 वर्ष सेवा सुशासन निर्धर कल्याणाय प्रशासनेन समर्पिताः। अशेष जगते मासेऽस्मिन् 21 दिनाङ्के अन्ताराष्ट्रिय योग दिवसः परिपालयिष्यति। रक्षामन्त्रालयेन भारतीय वायुसेना विमानैः लद्दाख वासिनां कृते वायु यात्रा सुविधां पुनः प्रारब्धुं प्रस्तावः एकः अभिस्वीकृतः। धन्यवादाः सुषमायै। साप्ताहिक वार्ताभ्यः पश्चात् वयं ज्ञान विज्ञान निदर्शन प्रभागं प्रस्तौमः। अद्य एतस्मिन् उपक्रमे साक्षात्कारार्थम् अस्माभिः सह अतिथित्वेन समुपस्थितोऽस्ति आचार्य राजधर मिश्रः, व्याकरण विभागाध्यक्षः, कुलसचिवश्च जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालय जयपुरतः। भवता सह संवादञ्च विदधाति श्री सुरेश चन्द्र शर्मा। प्रियाः संस्कृति सम्पोषकाः श्रोतृवर्याः, आकाशवाण्याम् अद्य अस्माकं मध्ये विराजन्ते जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य व्याकरण विभागाध्यक्षाः प्रोफेसर राजधर मिश्र वर्याः। एते इदानीं तत्र कुलसचिव पदमपि अलङ्कुर्वन्ति। अनेकविध शास्त्रस्य विद्वांसः इमे मूलतो वैयाकरणाः, अतः अद्य व्याकरण विषये एव चर्चां करिष्यामि। स्वागतम् अत्र भवतां श्रीमन्। स्वागतं भवताम् अन्येषां सर्वेषामपि श्रोतॄणां कृतेपि। मान्यवर, संवाद प्रभागस्य प्रथमे अंशे प्रश्नः यत् कस्याः अपि भाषायाः सम्यक् ज्ञानं केन माध्यमेन भवितुं शक्नोति, कथं तस्याः भाषायाः प्रयोगे लेखने च जनः दक्षो भवति, संस्कृत भाषायाः सम्यक् ज्ञानाय किम् आवश्यकं वर्तते, तत्र भवतां किम् अभिमतम् इति जिज्ञासा। इदानीं भवता यत् पृष्टं कस्याः अपि भाषायाः सम्यक् ज्ञानं केन माध्यमेन भवितुं शक्नोति, कथं तस्याः भाषायाः प्रयोगे लेखने च जनः दक्षो भविष्यति। अत्र प्रथमम् इदम् अवधेयं यत् भाषाणां विशेषतो मानवानां स्वकीयं मनसि चिन्तितं स्वाभिप्रायं प्रकटयितुं परस्परं व्यवहर्तुं वा अर्थात् भावाभिव्यक्तेः प्रमुखं साधनम् एव। भाषा एव मानवानां परस्परम् एको अन्यं प्रति व्यवहारसाधनं भवति। एषा हि भाषा शब्दमूला शब्दसमूहात्मिकैव, परं केवलं शब्दसमूह एव भावं प्रकटयितुं समर्थो न भवति। यावत्पर्यन्तं केनापि निश्चितक्रमेण नियतनियमरीत्या वा तस्य शब्दसमूहस्य प्रयोगो न भवति। अतः व्यवहारसाधनभूतायां भाषायां प्रयुक्तस्य शब्दस्य सम्यग् अर्थबोधाय नियमविशेषस्य ज्ञानम् आवश्यकं भवति। स नियम एव व्याकरणमिति कथ्यते। अतः कस्याः अपि भाषायाः सम्यक् ज्ञानं तदा एव सम्भवं यदा तस्याः भाषायाः व्याकरणस्य ज्ञानं भवेत्। अतएव संस्कृतभाषायाः अपि सम्यक् ज्ञानाय संस्कृतव्याकरणस्य ज्ञानम् अपि आवश्यकं भवति। मान्यवर्याः, सम्प्रति प्रश्नः यत् व्याकरणम् अन्येभ्यः शास्त्रेभ्यः प्रधानं कथ्यते, तत्र किं कारणम्, अत्र भवतां को विचारः? सत्यं, व्याकरणं सर्वशास्त्रेषु प्रधानं भवति। यतोहि व्याकरणं नाम शब्दानुशासनं शास्त्रमिति। व्याकरणशब्दस्य अर्थेन एव ज्ञायते
यतो हि व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः येन तद् व्याकरणम् अर्थात व्याकृति साधनं व्याकरणम् व्याकृतिश्च व्युत्पत्तिः व्युत्पत्तिश्च विशेषेण उत्पत्तिः तादृश विशेष निर्वचनं येन शब्दस्य अर्थस्य च स्पष्ट ज्ञानं संभवम् एवं भूतं शब्द निर्वचनकं विश्लेषणकं वा शास्त्रं भवति व्याकरणम् एतेन शब्दस्य अनुशासनं नियमनं वा भवति येन साधनेन तत् शब्द विश्लेषण साधनं व्याकरणमिति सर्वमपि शास्त्रं शब्दमयेव भवति सर्वोऽपि व्यवहारः शब्देनैव प्रचलति अतः सर्वस्यापि शब्दस्य विवेचकं शास्त्रं व्याकरणं तथा सर्वेषामपि शास्त्राणां शब्दमयत्वात् न हि व्याकरणं विना कस्यापि शास्त्रस्य ज्ञानं संभवम् तस्मात् सर्वेषु शास्त्रेषु व्याकरणस्य प्राधान्यं भवति सर्वेषु शास्त्रेषु व्याकरणं प्रधानं कथ्यते अतएव शब्दमयस्य वेदस्यापि प्रतिपादकम् अर्थबोधकं शास्त्रं व्याकरणमेव अतः वेदस्य षडङ्गेषु मुख्यं मुखमिव प्रधानम् इदं व्याकरणं कथ्यते वेदस्य साक्षात् उपकारकत्वात् इदम् अत्यन्तम् अन्तरङ्गम् तस्मात् वेदाङ्गेषु प्रधानं व्याकरणम् इत्यपि उच्यते। महोदयाः बहुषु व्याकरणेषु सस्वपि पाणिनीय व्याकरणस्य अत्यन्तं महत्त्वं प्रतिपादयन्ति जनाः तत्र किं कारणं संक्षेपेण सम्बोध्यताम्। सत्यं भवता उक्तम् पाणिनीयं व्याकरणम् अत्यन्तं परीक्षितं सर्वांगपूर्णं वैदिक लौकिकोभय शब्द निर्वचन पूर्वक तत्तद अर्थबोधन क्षमं वर्तते इदं च अत्यन्तं सुनिबद्धं विलक्षणम् अन्यत् व्याकरणं किमपि लौकिक शब्द निर्वचनकमेव किमपि वैदिक शब्दम् अधिकृत्य एव परं पाणिनीयं व्याकरणं सर्वथोभयविधोपकारकं वर्तते केषां शब्दानां निर्वचनम् अत्र इति प्रसंगे भाष्यकाराः कथयन्ति लौकिकं वैदिकं च लौकिकं तावत् गौरस्वो पुरुषो हस्तिः वैदिकं च इषेतूर्ज्वा इत्यादि एवमेव शास्त्रीय लौकिकयोः सर्वव्यवहारं प्रथयति पाणिनिव्याकरणम् यथा अयुण इत्यादि क्रमेण शास्त्रीय वर्णमालायाः क्रमः चोकुः इत्यादि सूत्रेण लौकिकी वर्णमाला अपि अत्र प्रयुक्ता वर्तते संख्या विषये च तद् यथा एकत्वादि संख्या एवमेव बहुगणवतु डते इत्यादि संज्ञा इत्थम् उत्सर्गापवाद न्यायेन अत्यन्तं सूक्ष्मेक्षिकयोपनिबद्धम् इदं व्याकरणम् किञ्च सूत्रवार्तिक भाष्यादि दिशा सुव्यवस्थितं त्रिमुनि व्याकरणत्वेन प्रथितं पाणिनि व्याकरणम् अन्य व्याकरणेभ्यो अत्यन्तं विशिष्टं वर्तते अतएव पाणिनीय व्याकरणस्य महत्त्वं तस्य च अध्ययनम् अध्यापनम् अत्र सर्वत्र विद्वत्सु दृश्यते सर्वेषु विद्यालयेषु महाविद्यालयेषु प्राच्योविद भयविद सर्वत्र शिक्षण संस्थायां पाणिनि व्याकरणस्यैव प्रायः अध्ययनम् इदानीं प्रचलतीति तस्मात् पाणिनीय व्याकरणम् अत्यन्तं महत्वपूर्णं विशिष्टं च वर्तते अत्र नास्ति कश्चन सन्देहः। धन्यवादाः महोदयाः। अद्य व्याकरण विषये महत्वपूर्णं ज्ञानम् अस्माभिः सम्प्राप्तम् वयं धन्याः एवं कामयामहे यदग्रेपि अन्यस्मिन् वार्ता प्रसंगे भवन्तः आगत्य अस्मान् उपकुर्वन्तु इति पुनरेकवारम् आभारं प्रकटयामि। धन्यवादः भवतां समेषां कृतेपि संस्कृतभाषायाः प्रचाराय प्रसाराय भवन्तः सर्वेपि बद्धपरिकराः सन्ति एतदर्थं सर्वेषां कृतेपि आभारम् अहमपि प्रकटयामि एवमेव संस्कृतस्य विकासः भवेत् इति प्रार्थना अस्तु नमो नमः। आभार भार भरिता स्मः वयं श्रीमन्तं मिश्रपादं प्रति धन्यवादाश्च श्री सुरेशाय। माननीयाः श्रोतारः आसंसारं संस्कृतभाषायाः अध्येतारः समुपासकाः प्रेमिणश्च वा किं विशिष्टं व्यवहरन्तः सन्ति इति ज्ञातुं चलामः पुरुषोत्तम शर्मणं प्रति यो हि संस्कृत दिग्दर्शनस्य अस्मिन् चरणे संस्कृत जगतः विशिष्टाः वार्ताः संकलय्य प्रस्तौति।
संस्कृत संस्कृति विकास संस्थानेन गुरुवासरे आचार्य रामानुजन स्मृतौ व्याख्यानम् आयोजितम्। अस्मिन् व्याख्याने डॉक्टर सरिता पाठकः भारतीय संस्कृतेः संवाहकौ संस्कृतं संगीतं चेति विषये निज विचारान् प्रकटितवती। अयं कार्यक्रमः अन्तर्जालमाध्यमेन आयोजितः। राजस्थान संस्कृत अकादम्यात् जयपुरस्थेन वैदिक हेरिटेज पाण्डुलिपि शोध संस्थानेन च मंगलवासरे 5 दिवसीया पाण्डुलिपि कार्यशाला समारब्धा। एषा कार्यशाला राजस्थानस्य बीकानेर नगरे समायोजिता। गुरुवासरे जून मासस्य प्रथमे दिने सम्पूर्ण संस्कृत जगति संस्कृत पत्रकारिता दिवसः परिपालितः। अवधेयं यत् 66-1800 वर्षे अस्मिन् एव दिने वाराणस्याः काशी विद्या सुधानिधि पत्रिका प्राकाश्यमागता। नवदिल्लीस्थेन केन्द्रीय संस्कृत विश्वविद्यालयेन शुक्रवासरे मासिक पुस्तक समीक्षा कार्यक्रमः समायोजितः। अस्मिन् कार्यक्रमे वेदमञ्जूषा पुस्तकस्य समीक्षा अभवत्। एतत् पुस्तकं 17 खण्डेषु प्रकाशितमस्ति। मित्राणि, भारतीय ज्ञान परम्परायां पुरा मनोरञ्जनेन सह बालानां जिज्ञासाभिवर्धनाय प्रयुज्यन्ते स्म प्रहेलिकाः। सम्प्रत्यपि परम्परेयं नाना नामभिः सह परिपाल्यन्ते। अस्तु, शृण्मः अद्य कां प्रहेलिकां पृच्छति डॉक्टर साधना। बालाः, अद्य अहम् एकां प्रहेलिकां पृच्छामि। प्रहेलिका अस्ति सूर्यं दृष्ट्वा आगच्छामि, छायां दृष्ट्वा लज्जामि। यदि मां स्पृशति वायुः तर्हि तत्र समाविशामि। कथयतु कथयतु कोऽस्मि। पुनः सूर्यं दृष्ट्वा आगच्छामि, छायां दृष्ट्वा लज्जामि। यदि मां स्पृशति वायुः तत्र अहं समाविशामि। कथयतु कथयतु कोऽस्मि। उत्तरम् अस्ति स्वेदः। धन्यवाद साधनायै। प्रहेलिकायां मग्नाः श्रोतृवृन्दाः। भारतस्य वैविध्यमेव अस्ति भारतस्य वैशिष्ट्यम्। एतासु एव विशेषतासु भाषागतापि अस्ति एका अन्यतमा विशिष्टता। नाना भाषाभाषिणः सन्तोऽपि वयं स्मः एकात्मभूताः भारतीयाः। इदानीम् एकं भारतं श्रेष्ठं भारतम् इति प्रभागविशिष्टं प्रति चलामः, यत्र मुदिता वेतालः संस्कृत हिन्दी कुमाऊनी इति भाषात्रये 5 वाक्यानि उपस्थापयति। प्रथमं वाक्यमस्ति भवती कुतः आगच्छति। पहला वाक्य है आप कहाँ से आ रही हैं। कुमाऊनी में आफू कैती बे आमच्छा। द्वितीयं वाक्यमस्ति अहं वाराणसीतः आगच्छामि। दूसरा वाक्य है मैं वाराणसी से आ रही हूँ। कुमाऊनी में मैं वाराणसी बे आमूयु। तृतीयं वाक्यमस्ति कृपया वाराणसी यात्रायाः कानिचित् संस्मरणानि विज्ञापयतु। तीसरा वाक्य है कृपया वाराणसी यात्रा के कुछ संस्मरण बताएं। कुमाऊनी में बनारस जई क्वे याद बते दियो। चतुर्थं वाक्यमस्ति काशी विश्वनाथ दर्शनम गंगा स्नानम बनारस हिंदू विश्वविद्यालयम च मह्यम सर्वाधिकानि दर्शनीयानि प्रतीतानि। चौथा वाक्य है काशी विश्वनाथ दर्शन गंगा स्नान व बनारस हिंदू विश्वविद्यालय मुझे सर्वाधिक दर्शनीय लगे। कुमाऊनी में काशी विश्वनाथ दर्शन गंगा स्नान व बनारस हिंदू विश्वविद्यालय मैं की सबू है बेभल। पंचमं वाक्यमस्ति अहमपि शीघ्रं वाराणस्यां गत्वा एतेषां स्थलानां दर्शनं करिष्यामि। पांचवा वाक्य है मैं भी शीघ्र वाराणसी जाकर इन स्थलों के दर्शन करना चाहूंगी। कुमाऊनी में मैंने जल्दी वाराणसी जाबे इन जगू दर्शन करन चहुल। धन्यवादाः। सुरभारती समुपासकाः श्रोतारः साम्प्रतम् अन्वीक्षकेति प्रभागान्तर्गतं शृण्मः किमस्ति ऐतिह्यं ख्रिस्ताब्दान्तस्य दिवसस्येति। 47-उत्तरैकोनविंशतितमे वर्षे अस्मिन्नेव दिने आङ्ग्लशासने भारतस्य अन्तिमः वायसरायः लॉर्ड माउण्टबेटनः देशस्य विभाजनस्य घोषणां कृतवान्। भारतस्य विभाजनस्य एषा घटना 3 जून योजना अथवा माउण्टबेटन योजना इति नाम्ना प्रसिद्धास्ति। पूर्व केन्द्रीय मन्त्री गोपीनाथ मुण्डे मार्ग दुर्घटनायाम् अस्मिन्नेव दिने 14-2000तमे वर्षे मृतः। श्रोतारः कार्यक्रमविषये भवतीनां च प्रतिक्रियाः अस्मान् सुतरां सम्प्रेरयन्ति। सततं भवन्तः भूरि सन्देशान् सम्प्रेषयन्तु इति कामयामहे वयम्। संस्कृत साप्ताहिकी इति विषये निज विचारान् ईमेल माध्यमेन सम्प्रेषयितुं निवेद्यन्ते भवन्तः। अस्माकं ईमेल सङ्केतोऽस्ति संस्कृतसाप्ताहिकी
@gmail.com। इदानीम् अत्रैवावसानं संघोषयामः। अग्रिमे सप्ताहे अभिनवाङ्कम् एकम् आदाय पुनरागमिष्यामः। तावदस्तु नमनं। भवतु च समेषां शुभं मङ्गलम्।